ऋणमोचन महागणपतिस्तोत्रं विनियोगः। ॐ अस्य श्री ऋणमोचन महागणपतिस्तोत्रमन्त्रस्य भगवान् शुक्राचार्य ऋषिः ऋणमोचन गणपतिः देवता मम ऋणमोचनार्थं जपे विनियोगः। ॐ स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धु नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये एकाक्षरम् एकदन्तम् एकब्रह्मसनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्पैः पूज्यमानं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पैः पूज्यमानं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये भद्रजातं च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तये यः पठेत् ऋणहरं स्तोत्रं प्रातः काले सुधीनरः षण्मासाभ्यन्तरे चैव ऋणच्छेदो भविष्यति। ऋणमोचन महागणपतिस्तोत्रं श्रीगणेशार्पणमस्तु। ॐ गङ्गणपतये नमः। ऋणमोचन महागणपतिस्तोत्रं विनियोगः। ॐ अस्य श्री ऋणमोचन महागणपतिस्तोत्रमन्त्रस्य भगवान् शुक्राचार्य ऋषिः ऋणमोचन गणपतिः देवता मम ऋणमोचनार्थं जपे विनियोगः। ॐ स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धु नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये एकाक्षरम् एकदन्तम् एकब्रह्मसनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्पैः पूज्यमानं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पैः पूज्यमानं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये भद्रजातं च रूपं च
पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तये। यः पठेत् ऋणहरं स्तोत्रं प्रातःकाले सुधीनरः षण्मासाभ्यन्तरे चैव ऋणच्छेदो भविष्यति। ऋणमोचन महागणपतिस्तोत्रं श्रीगणेशार्पणमस्तु। ॐ गङ्गणपतये नमः। ऋणमोचन महागणपतिस्तोत्रं विनियोगः। ॐ अस्य श्रीऋणमोचन महागणपतिस्तोत्रमन्त्रस्य भगवान् शुक्राचार्य ऋषिः ऋणमोचन गणपतिः देवता मम ऋणमोचनार्थं जपे विनियोगः। ॐ स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धु नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तम् एकब्रह्मसनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। भद्रजातं च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तये। यः पठेत् ऋणहरं स्तोत्रं प्रातःकाले सुधीनरः षण्मासाभ्यन्तरे चैव ऋणच्छेदो भविष्यति। ऋणमोचन महागणपतिस्तोत्रं श्रीगणेशार्पणमस्तु। ॐ गङ्गणपतये नमः। ऋणमोचन महागणपतिस्तोत्रं विनियोगः। ॐ अस्य श्रीऋणमोचन महागणपतिस्तोत्रमन्त्रस्य भगवान् शुक्राचार्य ऋषिः ऋणमोचन गणपतिः देवता मम ऋणमोचनार्थं जपे विनियोगः। ॐ स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धु नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तम् एकब्रह्मसनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनं
नीलपुष्पैः पूज्यमानं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये भद्रजातं च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तये यः पठेत् ऋणहरं स्तोत्रं प्रातःकाले सुधीनरः षण्मासाभ्यन्तरे चैव ऋणच्छेदो भविष्यति। ऋणमोचन महागणपतिस्तोत्रं श्रीगणेशार्पणमस्तु। ॐ गङ्गणपतये नमः। ऋणमोचन महागणपतिस्तोत्रं विनियोगः। ॐ अस्य श्रीऋणमोचन महागणपतिस्तोत्रमन्त्रस्य भगवान् शुक्राचार्य ऋषिः ऋणमोचन गणपतिः देवता मम ऋणमोचनार्थं जपे विनियोगः। ॐ स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धु नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये एकाक्षरम् एकदन्तम् एकब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्पैः पूज्यमानं नमामि ऋणमुक्तये पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पैः पूज्यमानं नमामि ऋणमुक्तये धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पैः पूज्यमानं नमामि ऋणमुक्तये सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये भद्रजातं च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तये यः पठेत् ऋणहरं स्तोत्रं प्रातःकाले सुधीनरः षण्मासाभ्यन्तरे चैव ऋणच्छेदो भविष्यति। ऋणमोचन महागणपतिस्तोत्रं श्रीगणेशार्पणमस्तु। ॐ गङ्गणपतये नमः। ऋणमोचन महागणपतिस्तोत्रं विनियोगः। ॐ अस्य श्रीऋणमोचन महागणपतिस्तोत्रमन्त्रस्य भगवान् शुक्राचार्य ऋषिः ऋणमोचन गणपतिः देवता मम ऋणमोचनार्थं जपे विनियोगः। ॐ स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धु नमामि ऋणमुक्तये महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये एकाक्षरम् एकदन्तम् एकब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं
नमामि ऋणमुक्तायै कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्पैपूज्यमानं नमामि ऋणमुक्तायै पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैपूज्यमानं नमामि ऋणमुक्तायै नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पैपूज्यमानं नमामि ऋणमुक्तायै धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पैपूज्यमानं नमामि ऋणमुक्तायै सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैपूज्यमानं नमामि ऋणमुक्तायै भद्रजातं च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तायै यः पठेत् ऋणहरं स्तोत्रं प्रातःकाले सुधीनरः षण्मासाभ्यन्तरे चैव ऋणच्छेदो भविष्यति। ऋणमोचन महागणपतिस्तोत्रं श्रीगणेशार्पणमस्तु। ॐ गङ्गणपतये नमः। ऋणमोचन महागणपतिस्तोत्रं विनियोगः। ॐ अस्य श्रीऋणमोचन महागणपतिस्तोत्रमन्त्रस्य भगवान् शुक्राचार्य ऋषिः ऋणमोचन गणपतिः देवता मम ऋणमोचनार्थं जपे विनियोगः। ॐ स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धु नमामि ऋणमुक्तायै महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तायै एकाक्षरम् एकदन्तम् एकब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तायै शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तायै रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैपूज्यमानं नमामि ऋणमुक्तायै कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्पैपूज्यमानं नमामि ऋणमुक्तायै पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैपूज्यमानं नमामि ऋणमुक्तायै नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पैपूज्यमानं नमामि ऋणमुक्तायै धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पैपूज्यमानं नमामि ऋणमुक्तायै सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैपूज्यमानं नमामि ऋणमुक्तायै भद्रजातं च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तायै यः पठेत् ऋणहरं स्तोत्रं प्रातःकाले सुधीनरः षण्मासाभ्यन्तरे चैव ऋणच्छेदो भविष्यति। ऋणमोचन महागणपतिस्तोत्रं श्रीगणेशार्पणमस्तु। ॐ गङ्गणपतये नमः। ऋणमोचन महागणपतिस्तोत्रं विनियोगः। ॐ अस्य श्रीऋणमोचन महागणपतिस्तोत्रमन्त्रस्य भगवान् शुक्राचार्य ऋषिः ऋणमोचन गणपतिः देवता मम ऋणमोचनार्थं जपे विनियोगः। ॐ स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धु नमामि ऋणमुक्तायै महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तायै
एकाक्षरम् एकदन्तम् एकब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। भद्रजातं च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तये। यः पठेत् ऋणहरं स्तोत्रं प्रातःकाले सुधीनरः षण्मासाभ्यन्तरे चैव ऋणच्छेदो भविष्यति। ऋणमोचन महागणपतिस्तोत्रं श्रीगणेशार्पणमस्तु। ॐ गङ्गणपतये नमः। ऋणमोचन महागणपतिस्तोत्रं विनियोगः। ॐ अस्य श्रीऋणमोचन महागणपतिस्तोत्रमन्त्रस्य भगवान् शुक्राचार्य ऋषिः ऋणमोचन गणपतिः देवता मम ऋणमोचनार्थं जपे विनियोगः। ॐ स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धु नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तम् एकब्रह्म सनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। भद्रजातं च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तये। यः पठेत् ऋणहरं स्तोत्रं प्रातःकाले सुधीनरः षण्मासाभ्यन्तरे चैव ऋणच्छेदो भविष्यति। ऋणमोचन महागणपतिस्तोत्रं श्रीगणेशार्पणमस्तु। ॐ गङ्गणपतये नमः। ऋणमोचन महागणपतिस्तोत्रं विनियोगः। ॐ अस्य श्रीऋणमोचन महागणपतिस्तोत्रमन्त्रस्य भगवान् शुक्राचार्य ऋषिः
ऋणमोचनगणपतिः देवता मम ऋणमोचनार्थं जपे विनियोगः। ॐ स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धु नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तम् एकब्रह्मसनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। भद्रजातं च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तये। यः पठेत् ऋणहरं स्तोत्रं प्रातःकाले सुधीनरः षण्मासाभ्यन्तरे चैव ऋणच्छेदो भविष्यति। ऋणमोचन महागणपतिस्तोत्रं श्रीगणेशार्पणमस्तु। ॐ गङ्गणपतये नमः। ऋणमोचन महागणपतिस्तोत्रं विनियोगः। ॐ अस्य श्रीऋणमोचन महागणपतिस्तोत्रमन्त्रस्य भगवान् शुक्राचार्य ऋषिः ऋणमोचनगणपतिः देवता मम ऋणमोचनार्थं जपे विनियोगः। ॐ स्मरामि देवदेवेश वक्रतुण्डं महाबलं षडक्षरं कृपासिन्धु नमामि ऋणमुक्तये। महागणपतिं देवं महासत्त्वं महाबलं महाविघ्नहरं सौम्यं नमामि ऋणमुक्तये। एकाक्षरम् एकदन्तम् एकब्रह्मसनातनम् एकमेवाद्वितीयं च नमामि ऋणमुक्तये। शुक्लाम्बरं शुक्लवर्णं शुक्लगन्धानुलेपनं सर्वशुक्लमयं देवं नमामि ऋणमुक्तये। रक्ताम्बरं रक्तवर्णं रक्तगन्धानुलेपनं रक्तपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। कृष्णाम्बरं कृष्णवर्णं कृष्णगन्धानुलेपनं कृष्णपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। पीताम्बरं पीतवर्णं पीतगन्धानुलेपनं पीतपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। नीलाम्बरं नीलवर्णं नीलगन्धानुलेपनं नीलपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। धूम्राम्बरं धूम्रवर्णं धूम्रगन्धानुलेपनं धूम्रपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। सर्वाम्बरं सर्ववर्णं सर्वगन्धानुलेपनं सर्वपुष्पैः पूज्यमानं नमामि ऋणमुक्तये। भद्रजातं च रूपं च पाशाङ्कुशधरं शुभं सर्वविघ्नहरं देवं नमामि ऋणमुक्तये। यः पठेत् ऋणहरं स्तोत्रं प्रातःकाले सुधीनरः षण्मासाभ्यन्तरे चैव
ऋणच्छेदो भविष्यति। ऋणमोचन महागणपति स्तोत्रम् श्रीगणेशार्पणमस्तु। ॐ गङ्गणपतये नमः।